एभ्यो निषादेभ्यो नमो नम ऋकृभ्यो धन्वभ्यो नमो नमो मृगजुभ्यश्वनेभ्यो नमो नमश्वाभ्यश्वपदेभ्यो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो प्रतिसत्ताय च नमो काम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः स्तोक्याय च अवगान्याय च नमो पुण्याय च कक्ष्याय च नमः स्लवाय च प्रतिस्लवाय च नमः आशुषेनाय च आशुरथाय च नमः शूराय चावभिन्दते च नमो अर्जुने च वरोधिने च नमो बिल्लिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमः तीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च धीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमस्कम्भवे च मयोभवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च तोल्याय च नमः पाद्याय च वाद्याय च नमः प्रकरणाय च उत्करणाय च नमः आधार्याय च आलाद्याय च नमः कक्ष्याय च भेन्याय च नमः स्थिकत्याय च प्रभास्याय च नमः ईरिण्याय च प्रपथ्याय च नमः इदुंशिलाय च क्षयनाय च नमः कवर्दिने च पुलस्तये च नमः गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेह्याय च नमः काट्याय च गर्थाय च नमो हृदयाय च निवेश्याय च नमः पाकंसप्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लोप्याय च नमो ऊर्व्याय च सोर्म्याय च पर्ण्याय च पर्णघत्याय च नमो बकुरमानाय च अभिघ्नते च नमः आखिदते च प्रखिदते च नमो भक्तिर्गेभ्यो द्रापयन् सरस्वते दरिद्रन्नीललोहिताम् येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममुत् ताते रुद्रशिवा तनुं शिवा विश्वाः भेषजीम्